प्रियमित्राणि नमस्कारः। संस्कृतभारत्याः पत्राचारद्वारा संस्कृतम् इत्यस्मिन् पाठ्यक्रमे भवतां पुनरेकवारं स्वागतम्। अद्य वयं सप्तमपाठस्य तृतीयं खण्डं पठिष्यामः, यस्य शीर्षकः वर्तते सुभाषितानि इति। मित्राणि, सज्जनानां संगतिः किं किं कर्तुम् अर्हति अथवा पुरुषाय किं किं करोति इति विषयं बोधयितुम् अत्र एकः श्लोकः प्रदत्तः। तं श्लोकं वयम् आदौ पठामः। दूरीकरोति दुरितं विमलीकरोति चेतश्चिरन्तनमघं चुल्कीकरोति भूतेषु किञ्च करुणां बहुलीकरोति सत्सङ्गतिः कथय किं न करोति पुंसाम्। इदानीं वयम् अस्य श्लोकस्य पदच्छेदं कुर्मः। वस्तुतः श्लोके पदच्छेदस्य आवश्यकता न प्रतिभाति, तथापि केचन शब्दाः तथा वर्तन्ते येषां ज्ञानम् अपेक्षितं। तर्हि दूरीकरोति, अदूरं दूरं करोति इति दूरीकरोति। यः पार्श्वे अस्ति तस्य निराकरणं करोति, यः अस्ति तस्य निराकरणं, जो हमारे पास में है उसका निराकरण, उसको दूर कर दे, वह दूरीकरोति। पुनः दुरितम् इति स्वतंत्रपदं वर्तते। विमलीकरोति, अविमलं विमलं करोति इति विमलीकरोति। विमल शब्दस्य अर्थः पवित्रं। तर्हि अपवित्रं पवित्रं करोति इति पवित्रीकरोति इति वक्तुं शक्यते। तथैव विमलीकरोति। चेतश्चिरन्तनमघम् इति एकं पदं वर्तते। तत्र पश्यामश्चेत् चेतः इति एकं पदं, पुनः चिरन्तनं, चिरन्तनम् इति, अघम् इति अन्तिमम् इति। अत्र एकस्मिन्नेव पदे त्रीणि पदानि सन्ति। चेतः इति चेतस् शब्दः वर्तते। चेतस् शब्दः सकारान्त नपुंसकलिङ्गशब्दः, यथा मनस् शब्दः भवति तथैव चेत इति शब्दस्य अर्थः अपि मनः एव भवति। पुनः चिरन्तनम् इति अस्ति, नित्यम्, अघम् अर्थात् पापं। पुनः चुलुकीकरोति, चुलकं करोति इति चुलकीकरोति। भूतेषु, भूत इति सप्तमी विभक्तेः बहुवचनरूपं। पुनः किञ्च, अत्र किं, पुनः च, किमिति सर्वनामपदं, पुनः च इति अव्ययपदं वर्तते। करुणाम् इति स्वतन्त्रपदं। बहुलीकरोति इति एकं पदं वर्तते, यथा दूरीकरोति, विमलीकरोति, चुलुकीकरोति, तथैव बहुलीकरोति। अबहुलं बहुलं करोति इति बहुलीकरोति। बहुल शब्द का अर्थ यहाँ पे बहुत सारा है, तो अबहुलम अर्थात जो कम है उसको बहुल कर दे, जो ज़्यादा कर दे, वही बहुलीकरोति। पुनः सत्संगतिः एकं पदं वर्तते। सतां संगतिः, सत्संगतिः, सज्जनानां संगतिः सत्संगतिः इत्यपि वक्तुं शक्यते। पुनः कथय इति पदमस्ति। कथ इति धातुः वर्तते, लोटलकारस्य मध्यमपुरुषस्य एकवचनरूपम् एतद् वर्तते। किम् इति स्वतन्त्रपदं, न इति अव्ययपदं, करोति इति क्रियापदं, पुनः क्रीधातोः लटलकारस्य प्रथमपुरुष एकवचनं। पुंसाम् इति षष्ठी विभक्तिः बहुवचनम् अत्र वर्तते। एवं प्रकारेण अस्माभिः अस्य श्लोकस्य पदच्छेदः कृतः। इदानीं वयम् अस्य श्लोकस्य अन्वयं पठामः। तर्हि
अन्वयं पश्यामः। अत्र सत्सङ्गतिः इति पदं लिखितं यतोहि अन्वयकरणसन्दर्भे केचन शब्दाः भवन्ति येषां बाह्यतः आनयनं करणीयं भवति अर्थस्पष्टीकरणार्थम्। अतः अस्माभिः सत्सङ्गतिः अत्र स्वीकृतः। पुनः पश्यन्तु, पुस्तकेपि तथैव अस्ति। सत्सङ्गतिः दुरितं, प्रथमं पदं दुरितं किं दूरीकरोति, द्वितीयम् इत्युक्ते दुरितं दूरीकरोति, एकं वाक्यं लघुवाक्यं जातं। पुनः चेतः विमलीकरोति, चेतस् इति शब्दः वर्तते आसीत्, चेतः अर्थात् मनः विमलीकरोति, चेतः विमलीकरोति इति लघुवाक्यं। पुनः चिरन्तनम् अघं चुलिकीकरोति, अत्र चिरन्तनम् अघं चुलिकीकरोति इति अन्वयः, वाक्यं लघुवाक्यं। पुनः किञ्च भूतेषु करुणां बहुलीकरोति, किञ्च इति भूतेषु करुणां बहुलीकरोति। इदानीं कदाचित् स्पष्टः अर्थः अपि स्पष्टः जायमानः वर्तते, किञ्च भूतेषु करुणां बहुलीकरोति। अनन्तरं किं वर्तते, कथय, तदनन्तरं सत्सङ्गतिः पुंसां किं न करोति। इत्येवं प्रकारेण अस्य श्लोकस्य अन्वयः कृतः। इदानीं वयं पुस्तके यथा अन्वयार्थः दत्तः तम् अन्वयार्थं वयं पठामः। कृपया पश्यन्तु भवन्तः अपि। सत्सङ्गतिः इति एकं पदम् अस्माभिः योजितं, तस्यैव अर्थः सामान्यतया सत्सङ्गति अर्थात् सज्जनानां सहवासः अथवा सज्जनानां संगतिः। पुनः दुरितम अर्थात पाप कर्म, यह हम कह रहे हैं। फिर कह रहे हैं दूरी करोति निवारयति इति अर्थः अत्र लिखितः, दूर करता है, यह अर्थ है। पुनः चेतः अर्थात मनः, पूर्वमेव लिखितम् अस्माभिः। विमलीकरोति स्वच्छं करोति पवित्रं करोति इति भावः। चिरन्तनम् अर्थात पुरातनम्, अघं पापम् अकृत्यम् इति वक्तुं शक्यते। चुलकीकरोति अर्थात न्यूनीकरोति, कम करता है। और किंच अपि च भूतेषु अर्थात प्राणिषु, करुणाम अर्थात दयाम, बहुलीकरोति अर्थात अधिकाम करोति, अधिक करुणा का वर्धन करती है। पुनः कथय वद सत्संगतिः अर्थात सज्जनानां संगतिः, पुंसाम अर्थात पुरुषाणां किम न करोति इति प्रश्नः। किम न करोति, क्या नहीं करती है इति, अत्र किम न साधयति इति अर्थः उक्तः। तर्हि इदानीम् अस्माभिः एवं प्रकारेण अन्वयः दृष्टः, अन्वयार्थः अपि दृष्टः, पदच्छेदोऽपि दृष्टः। इदानीम् अस्य श्लोकस्य उत्तमः एकः अर्थः वर्तते, तम् अर्थं वयं तात्पर्यार्थं वयं पठामः। लोके सर्वेषां जनानां स्नेहिताः भवन्ति एव। इस संसार में सभी के स्नेही लोग होते ही हैं। तेषु स्नेहितेषु सज्जनानां संख्या तु न्यूना भवति। स्नेही लोगों में सज्जन पुरुषों की संख्या अत्यंत न्यून होती है, ऐसा ये कह रहे हैं। यतः स्वार्थपराः एव अधिकाः सन्ति लोके। कारण क्या बता रहे हैं कि इस संसार में अपना भला चाहने वाले लोग ही ज़्यादा मिलते हैं। तथापि अस्माभिः सज्जनानां सहवासः एव करणीयः इति वदन् सुभाषितकारः अत्र कारणमपि वदति। परंतु तथापि हमें सज्जन लोगों के साथ में ही रहना चाहिए, सज्जनों की ही संगति करना चाहिए। सुभाषितकार इस विषय को कह रहे हैं। क्या कह रहे हैं? सज्जनानां सहवासेन पुरुषाणां मनसि स्थिताः दुष्टाः विचाराः दूरं गच्छन्ति। पुनः मनः शुद्धं भवति, मन पवित्र हो जाता है। पुराकृतं पापमपि भस्म भवति, और जो हमने
अकृत्य किए हैं, जो कार्य नहीं करने योग्य हैं, वैसे कुछ कार्य हमने किए हैं, तो सत्संगति से वे पाप, वे कार्य भी नष्ट हो जाते हैं। अपि च प्राणिनां विषये दया अधिका भवति। अत्र लिखितमपि अस्ति, भूतेषु किंच करुणां बहुलीकरोति। अतः सज्जनानां स्नेहः मनुष्याणां किं वा न करोति, अर्थात सर्वविधानि मंगलानि अपि जनयति। कह रहे हैं कि सत इतना कुछ करती है, तो प्रश्न करते हैं यहाँ सुभाषितकार कि सत्संगति, सज्जन लोगों का संग जो है वह क्या नहीं कर सकती है, अर्थात सब कुछ वह कर सकती है। तो इतना सुंदर इस सुभाषित का अर्थ है, जिसको जानकर हम सत्संगति करने के लिए प्रेरित हों और अन्य लोगों को भी सत्संगति कराएं। अब हम दूसरा श्लोक इसी पाठ का पढ़ेंगे। मित्राणि, सज्जनानां विषये तेषां स्वभाव विषये नैकाः श्लोकाः रचिताः, तेषाम् अध्ययनमपि अस्माभिः कृतं। पुनः एकः उत्तमः श्लोकः अत्र लिखितः, सः अपि सज्जनानां कः स्वभावः, कीदृशः तेषां स्वभावः इति वदति। तर्हि पठामः तं श्लोकम्। किं चन्द्रमा प्रत्युपकारलिप्सया करोति गोभिः कुमुदावबोधम् स्वभाव एवोन्नवचेतसां सतां परोपकारव्यसनं हि जीवितम् परोपकारव्यसनं हि जीवितम् इति अयं श्लोकः। सामान्यतया स्पष्ट अत्यंत सरलः श्लोकः, स्पष्टार्थबोधकः श्लोकः, तथापि अस्य श्लोकस्य पदार्थ विग्रहः पदच्छेदं वयं पश्यामः। किम् इति प्रथमं पदं सर्वनामपदं वर्तते। इदानीं द्वितीयं पदं पश्यामः, चन्द्रमाः इति। अत्र मूलपदं चन्द्रमस् इति वर्तते। तस्यैव पदस्य प्रथमा विभक्तेः एकवचनान्तं रूपं चन्द्रमाः इति वर्तते। पुनः प्रत्युपकारलिप्सया इति एकं पदं वर्तते, परन्तु प्रत्युपकार इति अत्र एकः शब्दः, पुनः लिप्सया इति एकं भिन्नं पदं। तत्रापि प्रत्युपकार अर्थात् अत्र विच्छेदं कुर्मश्चेत् प्रति उपकार प्रत्युपकार, पुनः लिप्सया इति पदं वर्तते। लिप्सया लब्धुम् इच्छा इति लिप्सा, प्रत्युपकारस्य लिप्सा प्रत्युपकार लिप्सा। पुनः करोति क्रियापदं वर्तते, कर्ता है। गोभिः इति तृतीया विभक्तेः बहुवचनान्तरूपं। पुनः कुमुदावबोधम् इति एकं पदं। कुमुद अवबोधम् इति अत्र पश्यामश्चेत् कुमुद अवबोधम् इति अस्य पदस्य विच्छेदः। अनन्तरं स्वभाव, अत्र पदं तु वर्तते स्वभावः इति, संधिकारणतः विसर्गस्य अत्र लोपः। पुनः एवोन्नतचेतसाम् इति पदं वर्तते। एव उन्नतचेतसाम् इति एकं पदम्। उन्नतचेतसाम्, चेतसाम् इत्यत्र चेतस् इति शब्दः वर्तते, मनस् यथा भवति सकारान्तः, तस्य षष्ठी विभक्तेः बहुवचनान्तं रूपं चेतसाम्। पुनः सतां, सत् शब्दः, अत्र सत् इति शब्दस्य षष्ठी विभक्तेः बहुवचनं रूपं सताम्। अनन्तरं परोपकारव्यसनं। परोपकारव्यसनम् इति एकं पदं, तत्र पदेस्मिन् शब्दद्वयं, परोपकार पुनः व्यसनं।
अनन्तरं पश्यामश्चेत् हि इति पदं वर्तते, हि इति अव्ययपदमस्ति। अनन्तरं जीवितम् इति स्वतन्त्रपदं वर्तते। इत्येवं प्रकारेण अस्य श्लोकस्य पदविभागः अस्माभिः दृष्टः। इदानीम् अस्य श्लोकस्य वयम् अन्वयं करिष्यामः। चन्द्रमाः गोभिः कुमुदावबोधं प्रत्युपकारलिप्सया करोति किम्? पुनः उन्नतचेतसां सतां स्वभावः एव सः, अत्र ब्रैकेट् मध्ये तत्र दृष्टं सः इति लिखितं। सः अर्थात् कः? यः उन्नतचेतसः सः, तेषां जीवितं परोपकारव्यसनं हि इति एवं प्रकारेण अस्माभिः अस्य अन्वयः कृतः। इदानीं वयम् अस्य श्लोकस्य अन्वयार्थं पश्यामः। पुस्तके एव अस्माभिः तत्र सरल अर्थैः अन्वयार्थः दत्तः। पश्यामः तमर्थं। चन्द्रमाः अर्थात् चन्द्राः इति सामान्यः शब्दः, अर्थमपि ज्ञायते। गोभिः अत्र एकः विशिष्टः शब्दः दत्तः। तस्य अर्थः भवति किरणैः, अर्थात् चन्द्रमसः किरणैः कुमुदावबोधं, कुमुदपुष्पाणां विकसनम्, अवबोधनं, विकसनं, खिलना। कुमुद के पुष्प अर्थात कमल के फूलों का विकसन, खिलना इति अर्थः। प्रत्युपकारलिप्सया, प्रत्युपकारं प्राप्तुम् इच्छन्, उपकारं करोति चेत् सः अपि तस्मै उपकारं करोति इति भावनया इति अर्थः। हम सामान्य समाज में देखते हैं कि जब कोई उपकार करता है तो वह ये चाहता है कि सामने वाला भी उपकार हम पे करे, तो वही कहलाएगा प्रत्युपकार लिप्सया इति। करोति किम, क्या करता है क्या, ऐसा प्रश्न है। उन्नत चेतसाम अर्थात उदार चित्तानाम, येषां चित्तम अर्थात मनः विशालं भवति, तेषां सताम अर्थात सत्पुरुषाणां सज्जनानां स्वभावः एव, तेषां प्रकृति, उनका स्वभाव ही ऐसा होता है कि सह अर्थात वे, तेषां जीवितम, जीवितम अर्थात जीवनम, जीवन उनका, परोपकार व्यसनम ही अर्थात परोपकार रूपेण व्यसनेन युक्तमेव भवति किल, अर्थात जो सज्जन पुरुष होते हैं उनका जीवन ही परोपकार से लिप्त होता है। वे परोपकार करते ही रहते हैं, या अपेक्षा नहीं करते कि कोई उन पर परोपकार करे। यह सामान्यतया अन्वय के क्रम तक पहुँचते पहुँचते हम श्लोक का एक सामान्य अर्थ लगाने के योग्य हो जाते हैं। अतः अन्वयः श्लोकेषु अत्यंत प्रमुखः इति उच्यते। पुनः इदानीं वयम् अस्य उत्तमश्लोकस्य तात्पर्यार्थं पठामः। पश्यन्तु पुस्तके, स्वकिरणैः कुमुदपुष्पाणि विकासयति। चंद्रमा अपनी किरणों से, शीतल किरणों से जो कमल के फूल होते हैं उनका विकसन कराते हैं, उनको खिलाता है। चंद्रमा की किरणों से ही वे पुष्प खिलते हैं। किंतु एतानि कुमुदपुष्पाणि मम प्रत्युपकारं कुर्वन्तु इति इच्छा तस्य मनसि कदापि न भवति। परंतु क्या कभी आपने सोचा कि चंद्रमा ये सोच करके कुमुदों को का विकसन कराता है, कमल के पुष्पों को खिलाता है कि ये कमल के पुष्प भी मेरे लिए कुछ करें? ऐसा वह नहीं सोचता। सह तु अतीव सहज रूपेण तत्कार्यं करोति। वो चंद्रमा अत्यंत सहज रूप, उसको इस विषय से लेना ही देना नहीं होता है कि कोई मुझ पे उपकार करे। उसकी प्रकृति है, उसकी किरणों से कुमुद खिल जाते हैं, तो वह इस विषय में नहीं सोचता। एतादृशः परोपकारः उदारचित्तानां महात्मनां स्वभावः एव भवति। और जैसे चंद्रमा का स्वभाव है कि वह अनजाने में ही, स्वभाव में ही है उसके कुमुदों का विकसन, उसके स्वभाव में ही है, वैसे ही सज्जन पुरुषों का भी स्वभाव होता है कि वे परोपकार करते चलते हैं। क्यों? आगे देखिए, परोपकार रूप व्यसनम सर्वदा तेषां जीवने भवति। व्यसन के रूप में वे परोपकार को अपने जीवन में चरितार्थ कर लेते हैं, उन्हें परोपकार करने की आदत हो जाती है, ऐसा इस वाक्य का अर्थ हम कह सकते हैं। कस्माश्चिदपि प्रत्युपकारस्य निरीक्षाम् अकृत्वा एव ते स्वभाव सहजया प्रवृत्त्या
सर्वेषाम अपि उपकारम कुर्वन्ति। और विशेष बात यहाँ पे यह है, जिस प्रकार चंद्रमा प्रत्युपकार की अपेक्षा नहीं करता, वैसे ही सज्जन पुरुष भी, जिनका स्वभाव, जिनके परोपकार करना उनकी आदत में आ जाता है, वे कभी भी प्रत्युपकार की अपेक्षा नहीं करते, वे हमेशा परोपकार ही करते रहते हैं। तो मित्रों, इस श्लोक के माध्यम से सज्जन पुरुषों का स्वभाव कितना महान होता है, यह विषय हम एक अच्छे उदाहरण से जान पाए। इसी तरह सुभाषित में बहुत अच्छे अच्छे संदर्भ सामान्य और सरल भाषा में आपके समक्ष उपलब्ध कराते रहेंगे। तब तक धन्यवाद।